श्रीयंत्रोद्धारक हनुमति स्तोत्रम् नमामि दूतं रामस्य सुगदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदयस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुगदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63 कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदयस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः
त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुगदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुगदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं 32,00,00,000पेतं स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं
सर्ववानरयूथपम् किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करम् वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं
सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभिष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 30कोटिबीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनिस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभिष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं
श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनिस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनिस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परम् अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं
क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशलोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं द्वात्रिंशल्लक्षणोपेतं स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनिस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य दक्षिणस्थगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरिः साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशलोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते नमामि दूतं रामस्य सुखदं च सुरद्रुमं श्रीमारुतात्मसम्भूतं विद्युत्काञ्चनसन्निभं पीतवृत्तं महाबाहुं सर्वशत्रुनिवारणं रामप्रियतमदेवं भक्ताभीष्टप्रदायकं नानारत्नसमायुक्तं कुण्डलादिविराजितं 32,00,00,000 स्वर्णपीठविराजितं 63,00,00,000बीजसंयुक्तं द्वादशावर्ति प्रतिष्ठितं पद्मासनिस्थं देवं षट्कोणमण्डलमध्यगं चतुर्भुजं महाकायं सर्ववैष्णवशेखरं गदाभयङ्करं हस्तो हृदिस्थो सुकृताञ्जलिं हंसमन्त्रप्रवक्तारं सर्वजीवनियामकं प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकं सर्वदाभीष्टदातारं सतां वेदृणमहवे अञ्जनागर्भसम्भूतं सर्वशास्त्रविशारदं कपीनां प्राणदातारं सीतान्वेषणतत्परं अक्षादिप्राणहन्तारं लङ्कादहनतत्परं लक्ष्मणप्राणदातारं सर्ववानरयूथपं किङ्करः सर्वदेवाद्यः जानकीनाथस्य किङ्करं वासिनं चक्रतीर्थस्य
दक्षिणस्तगिरो सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगतः स भक्तिः सेव्यमानं नृपोत्तमः धूपदीपादिनैवेद्यः पञ्चखाद्यस्य शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं च विधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्यादिजोत्तमः वाञ्छितं लभतेऽभीष्टं क्षणमाशाभयन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् यन्त्रोद्धारकस्तोत्रं षोडशश्लोकसंयुतं श्रवणं कीर्तनं वा सर्वपापैः प्रमुच्यते इति श्री व्यासराजकृतं यन्त्रोद्धारक हनुमत्स्तोत्रं श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।